ॐ श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। अथातः स्नेहाध्यायं व्याख्यास्यामः इति स्माः भगवान् आत्रेयः। सांख्यै संख्यातसंख्येयै सहासीनं पुनर्वसुं जगद्धितार्थं पप्रच्छ वह्निवेशः स्वसंशयं। किं योनयः कति स्नेहा के च स्नेहगुणा पृथक् कालानुपाने के कस्य कति काश्च विचारणा कति मात्रा कथं माना का च केषुपदिश्यते कश्च केभ्यो हितः स्नेहः प्रकर्षः स्नेहनेचकः स्नेह्या केन च स्निग्धा स्निग्धाति स्निग्धलक्षणम्। किं पानात् प्रथमं पीते जीर्णे किंच हिताहितं के मृदु क्रूरकोष्ठा का व्यापदः सिद्धयश्च का अच्छे संशोधने चैव स्नेहे का वृत्तिरिष्यते विचारणा केषु योज्या विधिना केन तत्प्रभो स्नेहस्यामितविज्ञान ज्ञानम् इच्छामि वेदितुम्। अथ तत्संशयच्छेता प्रत्युवाच पुनर्वसुः स्नेहानां द्विविधा सौम्य योनिः स्थावरजङ्गमम्। तिलः प्रियालाभिषुको बिभीतकश्चित्राभयैरण्डमधुकसर्षपा कुसुम्बबिल्वारुकमूलकातसी निकोचकाक्षोडकरञ्जशिग्रुकाः स्नेहाशयास्तावरसङ्गीतास्तथा शुर्जङ्गमामत्स्यमृगासपक्षिण तेषां दधिक्षीरघृतामिषं वसा स्नेहेषु मज्जा च तथोपदिश्यते। सर्वेषां तैलजातानां तिलतैलं विशिष्यते बलार्थे स्नेहने चाग्र्यम् ऐरण्डं तु विरेचने कटूष्णं तैलम् ऐरण्डं वातश्लेष्महरं गुरु कषाय स्वादुतिक्तैश्च योजितं पित्तहन्त्रपि सर्पिस्तैलं वसा मज्जा सर्वस्नेहोत्तमा मताः एषु चैवोत्तमं सर्पिः संस्कारस्यानुवर्तनात् घृतं पित्तानिलहरं रसशुक्रौजसांहितं निर्वापणं मृदुकरं स्वरवर्णप्रसादनं मारुतघ्नं न च श्लेष्म वर्धनं बलवर्धनं त्वच्चं उष्णं स्थिरकरं तैलं योनिविशोधनं विद्धभग्नाहतभ्रष्ट योनिकर्णशिरोरुजि पौरुषोपचये स्नेहे व्यायामे चेष्यते वसा बलशुक्ररसश्लेष्म मेदो मज्जविवर्धनः मज्जाविशेषतोस्थां च बलकृत्स्नेहनेहितः सर्पिः शरदि पातव्यं वसा मज्जा च माधवे तैलं प्रावृषिणात्युष्ण शीते स्नेहं पिबेन्नरः वातपित्तादिको रात्रा उष्णे चापि पिबेन्नरः श्लेष्मादिको दिवा शीते पिबेच्चामलभास्करे अत्युष्णे वा दिवा पीतो वातपित्तादिकेन वा मूर्छां पिपासाम् उन्मादं कामलां वा समीरयेत् शीते रात्रो पिबन् स्नेहं
नरः श्लेष्माधिकोऽपि वा आनाहम् अरुचिं शूलं पाण्डुताम्बा समृच्छति जलम् उष्णं घृते पेयं यूषस्तैलेऽनुशस्यते वसामग्नोऽस्तु मण्डः स्यात् सर्वेषु उष्णम् अथाम्बुवा ओदनश्च विलेपी च रसो मासं पयोदधि यवागुसूपसाकौ च युषः काम्बलिकः खडः सक्तवस्तिलपिष्टं च मद्यं लेहस्तथैव च भक्ष्यम् अभ्यञ्जनं वस्तिस्तथा चोत्तरबस्तयः गण्डुषः कर्णतैलं च नस्तः कर्णाक्षितर्पणं 24 स्नेहस्य प्रविचारणाः अच्छपेयस्तु यः स्नेहो न तामाहुर्विचारणां स्नेहस्य सभिषग्द्रष्टः कल्पः प्राथमकल्पिकः रसैश्चोपहितः स्नेह समासव्यासयोगिभिः षड्भिस्त्रिषष्टिधा संख्यां प्राप्नोत्येकश्च केवलः एवम् एतश्चतुःषष्टिः स्नेहानां प्रविचारणा ओकर्तुव्याधिपुरुषान् प्रयोज्या जानता भवेत् अहोरात्रम् अहः कृष्णम् अर्धाहं च प्रतीक्षते प्रधाना मध्यमा रस्वा स्नेहमात्रा जरां प्रति इति तिस्रः समुद्दिष्टा मात्रा स्नेहस्य मानतः तासां प्रयोगान् वक्ष्यामि पुरुषं प्रति प्रभूतस्नेहनित्याये क्षुत्पिपासा सहा नराः पावकश्चोत्तमबलो येषां ये चोत्तमा बले गुल्मिनः सर्पदष्टाश्च विसर्पोपहताश्च ये उन्मत्ता कृच्छ्रमूत्राश्च गाढवर्चस एव च पिबेयुरुत्तमां मात्रां तस्याः पाने गुणान् शृणु विकारान् शमयत्येषां शीघ्रं सम्यक् प्रयोजिता दोषानुकर्षिणी मात्रा सर्वमार्गानुसारिणी बल्या पुनर्नवकरी शरीरेन्द्रियचेतसाम् अरुष्कस्फोटपीडका कण्डूपामाभिरर्दिताः कुष्ठिनश्च प्रमीढाश्च वातशोणितिकाश्च ये नातिबहुवाशिनश्चैव मृदुकोष्ठास्तथैव च पिबेयुर्मध्यमां मात्रां मध्यमश्चापि ये बले मात्रैषा मन्दविभ्रंशा न चाति बलिहारिणी सुखेन च स्नेहयति शोधनार्थे च युज्यते ये तु वृद्धाश्च बालाश्च सुकुमारा सुखोचिता रिक्तकोष्ठत्वम् अहितम् येषां मन्दाग्नयश्च ये ज्वरातिसारकासाश्च येषां चिरसमुत्थिताः स्नेहमात्रां पिबेयुस्ते रस्वां ये चावराबले परिहारे सुखाचैषा मात्रा स्नेहन ब्रह्मणि वृष्या बल्या निराबाधा चिरं चाप्यनुवर्तते वातपित्तप्रकृतयो वातपित्तविकारिणः चक्षुः कामः क्षतः क्षीणा वृद्धा बालास्तथा बला आयुः प्रकर्षकामश्च बलवर्णस्वरार्थिनः पुष्टिकामा प्रजाकामा सौकुमार्यार्थिनश्च ये दीप्त्योजः स्मृतिमेधाग्नि बुद्धीन्द्रियबलार्थिनः
पिबेयुः सर्पिरार्ताश्च दाहशस्त्रविषाग्निभिः प्रवृद्धश्लेष्ममेधस्काश्चलस्थूलगलोदराः वातव्याधिभिराविष्टा वातप्रक्रेतयश्च ये बलं तनुत्वं लघुतां दृढतां स्थिरगात्रतां स्निग्धश्लक्षणतनुत्वक्तां ये च काङ्क्षन्ति देहिनः कृमिकोष्ठाः क्रूरकोष्ठास्तथा नाडीभिरर्दिताः पिबेयुः शीतले काले तैलं तैलोचिताश्च ये वातातपसहाये च रुक्षाभाराद्वकर्षिताः संशुष्करेतो रुधिरा निष्पीतकफमेधसः अस्थिसन्धिशिरास्नायु मर्मकोष्ठमहारुजः बलवान् मारुतो येषां खानि चावृत्य तिष्ठति महच्चाग्निबलं येषां वसासात्म्याश्च ये नराः तेषां स्नेहयितव्यानां वसापानं विधीयते दीप्ताग्नयः क्लेशसः घस्मरा स्नेहसेविनः वातार्ता क्रूरकोष्ठाश्च स्नेह्या मज्जानम् आप्नुयुः एभ्यो हितो यो यः स्नेह सपरिकीर्तितः स्नेहस्य प्रकर्षौ तु सप्तरात्र त्रिरात्रकौ स्वेद्या शोधयितव्याश्च रुक्षावातविकारिणः व्यायाममद्यस्त्रीनित्या स्नेह्या सूर्ये च चिन्तकाः संशोधनाद्धृते येषां रुक्षणं सम्प्रवक्ष्यते न तेषां स्नेहनं सस्तम् उत्सन्नकफमेधसाम् अभिष्यन्नाननगुदा नित्यमन्दाग्नयश्च ये तृष्णामूर्च्छापरीताश्च गर्भिण्यस्तालुशोषिणः अन्नद्वेषश्छर्दयन्तो जठरामगरार्दिताः दुर्बलाश्च प्रतान्ताश्च स्नेहग्लानामदातुराः न स्नेह्या वर्तमानेषु ननस्तो बस्ति कर्मसु स्नेहपानात् प्रजायन्ते तेषां रोगासु दारुणा पुरीशं ग्रथितं रूक्षं वायुरप्रगुणो मृदुः पक्ताखरत्वं रोक्षं च गात्रस्यास्निग्धलक्षणं वातानुलोम्यं दीप्तोऽग्निर्वर्चः स्निग्धम् असंहतं मार्दवं स्निग्धता चाङ्गे स्निग्धानाम् उपजायते पाण्डुता गौरवं जाड्यं पुरीशस्या विपक्वता तन्द्रीररुचिरुत्केशः स्यात् अतिस्निग्धलक्षणं द्रवोष्णमनभिष्यन्ति भोज्यम् अन्नं प्रमाणतः नातिस्निग्धम् असङ्कीर्णं स्वः स्नेहं पातुमिच्छता पिबेत् संशमनं स्नेहम् अन्नकाले प्रकाङ्क्षितः शुद्ध्यर्थं पुनराहारे नेशे जीर्णे पिबेन्नरः उष्णोदकोपचारी स्यात् ब्रह्मचारी क्षपाशयः शक्रुन्मित्रानिलोद्गारान् उदीर्णश्चानधारयेत् व्यायाममुच्चैर्वचनं क्रोधशोकौ हि मातपौ वर्जयेत् अप्रवातं च सेवेत शयनासनं स्नेहं पीत्वा नरः स्नेहं प्रतिभुञ्जान एव च स्नेहमिथ्योपचाराद्धि जायन्ते दारुणा गदा मृदुकोष्ठस्त्रिरात्रेण
स्निह्यत्यच्छोपसेवया स्निह्यति क्रूरकोष्ठस्तु सप्तरात्रेण मानवः गुडम् इक्षुरसमस्तु क्षीरम् उल्लोडितं दधि पायसं कृशरं सर्पिः काश्मर्य त्रिफलारसं द्राक्षारसं पीलुरसं जलम् उष्णम् अथापि वा मद्यं वा तरुणं वीत्वा मृदुकोष्ठो विरिच्यते विरेचयन्ति नैतानि क्रूरकोष्ठं कदाचन भवति क्रूरकोष्ठस्य ग्रहण्यत्युल्बणानिला उदीर्णपित्ताल्पकफा ग्रहणी मन्दमारुता मृदुकोष्ठस्य तस्मात् स सुविरेच्यो नरः स्मृतः उदीर्णपित्ताग्रहणी यस्य चाग्निबलं महत् भस्मी भवति तस्याशु स्नेहः पीत्तोऽग्नितेजसा स जग्ध्वा स्नेहमात्रां ताम् ओजः प्रक्षारयन् बली स्नेहाग्निरुत्तं मां तृष्णां सोपसर्गाम् उदीरयेत् नालं स्नेहसमृद्धस्य क्षमायान्नं सुगुर्वपि स चेत्सु शीतं सलिलं नासादयति दह्यते यथैवाशीविषः कक्ष मध्यगः स्वविषाग्निना अजीर्णे यदि तु स्नेहे तृष्णा स्याच्छर्दयद्विषक् शीतोदकं पुनः पीत्वा भुक्त्वा रुक्षान्नम् उल्लिखेत् न सर्पिः केवलं पित्ते पेयं सामे विशेषतः सर्वं व्यनुरजेद्देहं हत्वा संज्ञां च मारयेत् तन्द्रासोत्क्लेश आनाहो ज्वरः स्तम्भो विसग्नता कुष्ठानि कण्डु पाण्डुत्वं सोफार्शास्य रचिस्तृषा जठरं ग्रहणी दोषा स्थैमित्यं वाक्यनिग्रहः शूलम् आमप्रदोषाश्च जायन्ते स्नेहविभ्रमात् तत्राप्युल्लेखनं सस्तं स्वेदः कालप्रतीक्षणं प्रतिव्याधिबलं बुद्ध्वा स्रंसनमेव च तक्रारिष्टप्रयोगश्च रूक्षपानान्नसेवनं मूत्राणां त्रिफलायाश्च स्नेहव्यापत्तिभेषजम् अकाले चाहितश्चैव मात्रया न च योजितः स्नेहो मिथ्योपचाराच्च व्यापद्येतातिसेवितः स्नेहात् प्रस्कन्दनं जन्तुस्त्रिरात्रो परतः पिबेत् स्नेहवद्द्रवम् उष्णं च त्र्यहं भुक्त्वा रसौदनम् एकाहो परतस्तद्वत् भुक्त्वा प्रच्छर्दनं पिबेत् स्यात्वसंशोधनार्थी ये वृत्तिः स्नेहे विरिक्तवत् स्नेहद्विषः स्नेहनित्या मृदुकोष्ठाश्च ये नरा क्लेशासः मद्यनित्यास्तेषाम् इष्टा विचारणा लावतैत्तिरमायुर हंसवाराः कुक्कुटाः गव्याजौरभ्रमात्स्याश्च रसास्युस्नेहनेहिता यवकोलकुलत्थाश्च स्नेहासगुडशर्कराः दाडिमं दधिसव्योषं रससंयोगसंग्रहः स्नेहयन्तीतिलाः पूर्वं जग्धा सस्नेहफाणिताः कृशराश्च बहुस्नेहास्तिलकाम्बलिकास्तथा फाणितं शृङ्गवेरं च तैलं च सुरया सह
पिबेत् रुक्षो भृतिर्मासैर्जीर्णे स्नीयाच्च भोजनं तैलं सुराया मण्डेन वसां मज्जानमेव वा पिबन्स फाणितं क्षीरं नरः स्निह्यति वातिकः धारोष्णं स्नेहसंयुक्तं पीत्वा सर्करं पयः नरः स्निह्यति पीत्वा वा सरं दध्नः सफाणितं पाञ्चप्रसृतिकी पेया पायसो मासमिश्रकः क्षीरसिद्धो बहुस्नेहः स्नेहयेत् अचिरान्नरं सर्पिस्तैलवसा मज्जा तण्डुलप्रसृतैः श्रुता पाञ्चप्रसृतिकी पेया पेया स्नेहनमिच्छता शौकरो वा रसः स्निग्धः सर्पिर्लवणसंयुतः पीतो द्विर्वासरे यत्नात् स्नेहयेत् अचिरान्नरम् ग्राम्यान् उपोदकं मांसं गुडं दधिपयस्तिलान् कुष्ठी शोथि प्रमेही च स्नेहनेन प्रयोजयेत् स्नेहैर्यथार्हं तान् सिद्धै स्नेहयेत् अविकारिभिः पिप्पलीभिर्हरितक्त्या सिद्धैस्त्रिफलयापि वा द्राक्षामलकमुयूषाभ्यां दध्ना चाम्लेन साधयेत् व्योष्यगर्भं भिषक् स्नेहं पीत्वा स्निह्यति तं नरः यवकोलकुलत्थानां रसाः क्षारः सुरादधि क्षीरसर्पिश्च तत्सिद्धं स्नेहनीयं घृतोत्तमं तैलमज्जवसा सर्पिर्बदरत्रिफलारसै योनिशुक्रप्रदोषेषु साधयित्वा प्रयोजयेत् गृह्णात्यम्बु यथा वस्त्रं प्रस्रवत्यधिकं यथाग्निजीर्यति स्नेहस्तथा स्रवति चाधिकः यथा वाक्लेद्यमृत्पिण्ड मासिक्तं त्वरया जलं स्रवति स्रंसते स्नेहस्तथा त्वरितसेवितः लवणोपहिता स्नेहा स्नेहयन्त्यचिरान्नरं तद्यभिस्यन्द्यरुक्षं च सूक्ष्मम् उष्णं व्यवायि च स्नेहमग्रे प्रयुञ्जीत ततः स्वेदम् अनन्तरं स्नेहस्वेदोपपन्नस्य संशोधनमथेतरत् तत्र श्लोकः स्नेह स्नेहविधिः कृत्स्न व्यापत् सिद्धि सभेषजा यथा प्रश्नं भगवता व्याहृतं चान्द्रभागिना इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्नेहाध्यायो नाम त्रयोदशोऽध्यायः इति श्री धन्वन्तरिरर्पणमस्तु।